मुद्रा बन रहा कल्पयन् वेदाः मेतं पुरुषं महन्तं आदित्यवर्णं तव सप्तस्ताः त्वमेवं सिद्धानन्द साईनाथ स्वामी उपाख्यं नमः इति नानाविध परिमल पत्रपुष्पाणि समर्पयामि यश्च जातभेदो निवृत्ति मम अन्तरिक्षे गुरुतं नमः जातभेद शेष नमामि सोममरादि यतो निदः वेदः सर्वं पर्षदति दुर्गान् विश्वः नावेन सिन्धुं दुरितार्चग्निः तां अग्निवर्णान् तव सात्वरं दिवैरोचनीं कामहरेषु दुष्टां युर्गान् देवीः शरणमहं प्रपद्ये सुकर सितर से नमः।